अथाल्बन्धरस्तोत्रम् स्वादयन्निह सर्वेषां त्रय्यन्तार्थं सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रः तं वन्दे यामुनाह्वयम्। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। नमो यामुनपादाब्ज रेणुभिः पावितात्मने विदिताखिलवेद्याय गुरवे विदितात्मने। नमो चिन्त्याद्भुतक्लिष्टज्ञानवैराग्यराशये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे। तस्मै नमो मधुजिदङ्घ्रिसरोजतत्त्वा ज्ञानानुरागमहिमातिशयन्तसिम्ने नाथाय नाथमुनये त्रपरत्र चापि नित्यं यदीयचरणौ शरणं मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्वा ज्ञानामृताब्धिपरिवाह शुभैर्वचोभिः लोकेऽवतीर्ण परमार्थसमग्रभक्ति योगाय नाथमुनये यमिनम्बराय। तत्त्वेन यश्चिदचिदीश्वर तत्स्वभाव भोगापवर्ग तदुपाय गतिरुदारः सन्दर्शयन्निरमिमीतपुराणरत्नं तस्मै नमो मुनिवराय पराशराय। माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। यन्मूर्ध्नि मे श्रुतिशिरस्सु च भाति यस्मिन् अस्मन्मनोरथपथः सकलः समेति। स्तोष्यामि नः कुलधनं कुलदैवतं तत् पादारविन्दमरविन्दविलोचनस्य। तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि सर्वपितामहाद्यैः कर्तुं तदीयमहिमस्तुतिमुद्यताय। मह्यं नमोऽस्तु कवये निरपत्रपाय। यद्वाश्रमावधि यथामतिवाप्यशक्तः स्तौम्येवमेव खलु तेऽपि सदा स्तुवन्तः। वेदाश्चतुर्मुखमुखाश्च महार्णवन्तः कोमज्जतोरणुकुलाचलयोर्विशेषः किञ्चैष शक्त्यतिशयेन न तेऽनुकम्प्यः स्तोतापि तु स्तुतिकृतेन परिश्रमेण। तत्र श्रमस्तु सुलभो मम मन्दबुद्धे ऋत्युद्यमोऽयमुचितो मम चाब्जनेत्र। नावेक्ष्यसे यदि ततो भुवनान्यमुनि नालं प्रभो भवितुमेव कुतः प्रवृत्तिः। एवं निसर्गसुहृदि त्वयि सर्वजन्तो स्वामिन्न चित्रमिदमाश्रितवत्सलत्वं स्वाभाविकानवधिकातिशयेषि त्रित्वं। नारायण त्वयि न मृष्यति वैदिकः कः। ब्रह्मा शिवः शतमखः परमेश्वराडि तेऽपि यस्य महिमार्णवविप्रुषस्ते। कः श्रीश्रियः परमसत्त्वसमाश्रयः कः। कः पुण्डरीकनयनः पुरुषोत्तमः कः। कस्यायुतायुतशतैककलांशकांक्षे विश्वं विचित्रचिदचित् प्रविभागवृत्तं। वेदापहारगुरुपातकदैत्यपीडा द्यापद्विमोचनमहिष्ठफलप्रदानै। पुण्यप्रजापशुपतिः परिपाति कस्य पादोदकेन स शिवः स्वशिरोधृतेन।
कस्योदरे हरविरञ्चि मुखप्रपञ्चः को रक्षति मम जनिष्ठ च कस्य नाभेः क्रान्त्वा निगीर्य पुनरुद्गिरति त्वदन्यः कः केन चैष परवानिति शक्यशङ्कः त्वं शीलरूपचरितैः परमप्रकृष्ट सत्त्वेन सात्विकतया प्रबलैश्च शास्त्रैः प्रख्यातदैव परमार्थविदां मतैश्च नैवासुरप्रकृतयः प्रभवन्ति बोद्धुम् उल्लङ्घिता त्रिविधसीमसमातिशायि सम्भावनं तव परिबृढिम स्वभावं मायाबलेन भवतापि निगुह्यमानं पश्यन्ति केचिदनिशं त्वदनन्यभावाः यदण्डमण्डान्तरगोचरं च यत् दशोत्तराण्यावरणानि यानि च गुणाः प्रधानपुरुषपरं पदं परात्परं ब्रह्म च ते विभूतयः वशीवदान्यो गुणवान् ऋजुः शुचि मृदुर्दयालुर्मधुरः स्थिरः समः कृतिकृतज्ञः त्वमसि स्वभावतः समस्तकल्याणगुणामृतोदधिः उपर्युपर्याब्जभुवोऽपि पुरुषान् प्रकल्प्यते शतमित्यनुक्रमात् गिरस्त्वदेकैकगुणावधिप्सया सदा स्थितानोद्यमतोऽतिशेरते त्वदाश्रितानां जगदुद्भवस्थिति प्रणाशसंसारविमोचनादयः भवन्ति लीलाविधयश्च वैदिका त्वदीयगम्भीरमनोनुसारिणः नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमोऽनन्तमहाविभूतये नमो नमोऽनन्तदैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमां त्वच्चरणारविन्दे अकिञ्चनो नान्यगतिः शरण्यः त्वत्पादमूलं शरणं प्रपद्ये न निन्दितं कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहं विपाकावसरे मुकुन्दः क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तभवार्णवान्त चिराय मे कूलमिवासि लब्धः त्वयापि लब्धं भगवन्निदानि मनोत्तमं पात्रमिदं दयायाः अभूतपूर्वं मम भावि किं वा सर्वं सहे मे सहजं हि दुःखं किन्तु त्वदग्रे शरणागतानां पराभवो नाथ न तेऽनुरूपः निराश कस्यापि न तावदुत्सहे महेश हातुं तव पादपङ्कजं रुषा निरस्तोऽपि शिशुः स्तनन्धयो न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिनि पादपङ्कजे निवेशितात्मा कथमन्यदिच्छति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरकं हि वीक्ष्यते त्वदङ्घ्रिमुद्दिश्य कदापि केनचित् यथा तथा वापि सकृत्कृतोऽञ्जलिः तदैव मुष्णत्यशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्णसंसारदवासु सुक्षिणीं क्षणेन निर्वाप्य पराञ्च निर्वृतिं प्रियच्छति त्वच्चरणारुणम्बुज द्वयानुरागामृतसिन्धुशीकरः विलासविक्रान्तपरापरालयं नमस्यदार्तिक्षपणे कृतक्षणं धनं मदीयं तव पादपङ्कजं कदा नु साक्षात्करवाणि चक्षुषा कदा पुनः शङ्खरथाङ्गकल्पक ध्वजारविन्दाङ्कुशवज्रलाञ्छनं
त्रिविक्रमः त्वच्चरणाम्बुजद्वयं मदीयमूर्धानमलङ्करिष्यति विराजमानो ज्वलपीतवाशसं स्मितातशीशूनशमामलच्छविं निमग्ननाभिं तनुमध्यमुन्नतं विशालवक्षस्थलशोभिलक्षणं चकाशतं ज्याकिणकर्कशैः शुभैः चतुर्भिराजानुविलम्बिभिर्भुजैः प्रियावतं सोत्पलकर्णभूषणः श्लथालकाबन्धविमर्धशंसिभिः उदग्रपीनां सविलम्बिकुण्डला लकावलीबन्धुरकम्बुकन्धरं मुखश्रियान्यकृतपूर्णनिर्मला मृतांशुबिम्बाम्बुरुहोज्ज्वलश्रियं प्रबुद्धमुग्धाम्बुजचारुलोचनं सबिभ्रमभ्रूलतमुज्ज्वलाधरं शुचिस्मितं कोमलगण्डमुन्नसं ललाटपर्यन्तविलम्बितालकं स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनूपुरादिभिः रथाङ्गशङ्खाशिगदाधनुर्वरै लसत्तुलस्यावनमालयोज्ज्वलं चकर्थयस्याभवनं भुजान्तरं तव प्रियं धाम यदीयजन्मभूः जगत्समस्तं यदपाङ्गसंश्रयं यदर्थमम्भोधिरमन्थ्यबन्धि च स्ववैश्वरूपेण सदानुभूतया व्यपूर्ववद्भिस्मयमादधानया गुणेन रूपेण विलासचेष्टितै सदा तवैवोचितया तव श्रिया तया सहासीनमनन्तभोगिनी प्रकृष्टविज्ञानबलैकधामनि फणामणिव्रातमयूखमण्डल प्रकाशमानोदरदिव्यधामनि निवासशय्यासनपादुकां सुको पधानवर्षातपवारणादिभिः शरीरभेदैस्तव शेषतां गतैः यथोचितं शेष इतीर्यते जनैः दाससखावाहनमासनं ध्वजो यस्ते वितानं व्यजनं त्रयीमयः उपस्थितं तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मर्दकिणाङ्कशोभिना त्वदीयभुक्तोज्झितशेषभोजिना त्वया निसृष्टात्मभरेण यद्यथा प्रियेण सेनापतिनान्यवेदिता तथानुजानन्तमुदारवीक्षणैः हताखिलक्लेशमलैः स्वभावतः त्वदानुकूल्ये करशैस्तवोचितैः गृहीत तत्तत्परिचारसाधनैः निषेव्यमाणं सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भर प्रबुद्धया मुग्धविदग्धलीलया क्षणाणुवच्छिप्तपरादिकालया प्रहर्षयन्तं महिषीं महाभुजम् अचिन्त्यदिव्याद्भुतनित्ययौवन स्वभावलावण्यमयामृतोदधिं श्रियः श्रियं भक्तजनैकजीवितं समर्थमापत्सखमर्थिकल्पकं भवन्तमेवानुचरन्निरन्तरं प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि शनाथजीवितः धिगशुचिमविनीतं निर्दयं मामलज्जं परमपुरुषयोऽहं योगिवर्याग्रगण्यैः विधिशिवसनकाद्यैर्ध्यातुमत्यन्तदूरं तव परिजनभावं कामये कामवृत्तः अपराधसहस्रभाजनं पतितं भीमभवार्णवोदरे अगतिं शरणागतं हरे कृपया केवलमात्मसात् कुरु अविवेकघनान्धदिङ्मुखे बहुधा सन्ततदुःखवर्षिणि भगवन् भवदुर्दिने पथः स्खलितं मामवलोकयाच्युत
न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रतः यदि मे न दयिष्यसे ततो दयनीयस्तव नाथ दुर्लभः तदहं त्वदृतेन नाथवान् मदृते त्वं दयनीयवान्न च विधिनिर्मितमेतदन्वयं भगवन् पालय मास्मजीहपः वपुरादिषु योऽपि कोऽपि वा गुणतोषानि यथा तथाविधः तदयं तव पादपद्मयो रहमद्देव मया समर्पितः मम नाथ यदस्ति योऽस्म्यहं सकलं तद्धि तवैव माधव नियतस्वमिति प्रबुद्धधि अथवा किं नु समर्पयामि ते अवबोधितवानि मां यथा मयि नित्यं भवदीयतां स्वयं कृपयैव मनन्यभोग्यतां भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसङ्गिनां भवनेष्वस्त्वपि कीटजन्म मे इतरावसथेषु मा स्म भू अपि मे जन्म चतुर्मुखात्मना सकृत्वदाकारविलोकनाशया तृणीकृतानुत्तमभुक्तिमुक्तिभिः महात्मभिर्मामवलोक्यतां नया क्षणेऽपि ते यद्विरहोति दुस्सह न देहं न प्राणान् न च सुखमशेषाभिलषितं न चात्मानं नान्यत् किमपि तव शेषत्वविभवात् बहिर्भूतं नाथ क्षणमपि सहेयातु शतधा विनाशं तत्सत्यं मधुमथन विज्ञापनमिदं दुरन्तस्यानादे रपरिहरणीयस्य महतो निहीनाचारोऽहं नृपसुरशुभस्यास्पदमपि दयासिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारं स्मारं गुणगणमितेच्छामि गतभिः अनेच्छन्नप्येवं यदि पुनरितेच्छन्निवरजः तमश्छन्नश्छद्म स्तुतिवचनभङ्गीमरचयम् तथापीत्थं रूपं वचनमबलं व्यापि कृपया त्वमेवैवं भूतं धरणिधर मे शिक्षय मनः पिता त्वं माता त्वं दयिततनयस्त्वं प्रियसुहृत् त्वमेव त्वं मित्रं गुरुरसिगतिश्चासि जगतां त्वदीयस्त्वद्भृत्यास्तव परिजनस्त्वद्गतिरहं प्रपन्नश्चैवं सत्यहमपि तवैवास्मि भरः जनित्वाहं वंशे महति जगति ख्यातयशसां शुचीनां युक्तानां गुणपुरुषतत्त्वस्थितिविदां निसर्गादेव त्वच्चरणकमलैकान्तमनसाम् अधोधः पापात्मा शरणदनिमज्जामि तमसि अमर्यादः क्षुद्र चलमतिरसूया प्रसबभूः कृतघ्नो दुर्मानी स्मरपरवशो वञ्चनपरः नृशंसः पापिष्ठः कथमहमितो दुःखजलधे रपारादुत्तीर्णस्तव परिचरेयं चरणयोः रघुवर यदभूस्त्वं तादृशो वायसस्य प्रणत इति दयालुर्यच्च चैद्यस्य कृष्ण प्रतिभवमपराधुर्मुग्धसायुज्यतो भूर्वद किमुपदमागस्तस्य तेऽस्ति क्षमायाः ननु प्रपन्ना सकृदेवनाथ तवाहमस्मीति च याचमानः तवानुकम्प्य स्मरतः प्रतिज्ञां मदेकवर्जं किमिदं व्रतं ते
अकृत्रिमत्वोच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तं पितामहं नाथ मुनिं विलोक्य प्रसीद मद्वृत्तमचिन्तयित्वा अकृत्रिमत्वोच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तं पितामहं नाथ मुनिं विलोक्य प्रसीद मद्वृत्तमचिन्तयित्वा यत्पदाम्भोरुहध्याना विध्वस्ताशेषकल्मषा वस्तुतामुपयातोऽहं यामुनेयं नमामि तं यत्पदाम्भोरुहध्याना विध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तम्।